लोकानुकंपाय अर्थाय हिताय सुखाय देवमनुसानम् देशेऽथ भिक्खवे धम्मम् आदिकल्याणम् मध्ये कल्याणम् पर्योसान कल्याणम् साथं संव्यञ्जनम् केवल परिपूर्णम् परिशुद्धम् ब्रह्मचर्यम् पकासेथ सर्वपापस्य अकरणम् कुशलस्य उपसम्पदा सचित्पर्योदपनम् एतम् बुद्धानुशासनम् धम्मं चरे सुचरितम् न तं दुच्चरितं चरे धम्मचारी सुखं सेति अस्मिन् लोके परं च न तावता धम्मधरो यावता बहुभाषति यो च अम्पं श्रुत्वा न धम्मं कायेन पश्यति सवे धम्मधरो होति यो धम्मं न पमज्जति। शरणं बुद्धं शरणं गच्छामि बुद्धं शरणं गच्छामि धम्मं शरणं गच्छामि धम्मं शरणं गच्छामि संघं शरणं गच्छामि संघं शरणं गच्छामि द्वितीयंपि बुद्धं शरणं गच्छामि द्वितीयंपि बुद्धं शरणं गच्छामि द्वितीयंपि धम्मं शरणं गच्छामि द्वितीयंपि धम्मं शरणं गच्छामि द्वितीयंपि संघं शरणं गच्छामि द्वितीयंपि संघं शरणं गच्छामि तृतीयंपि बुद्धं शरणं गच्छामि तृतीयंपि बुद्धं शरणं गच्छामि तृतीयंपि धम्मं शरणं गच्छामि।